ततो ब्रह्म भावेन तया च क्षत्र भावेन एको वैश्य भावेन पुनरग्रिमस्य च मूलरूपम् एकनेविति नवधा निर्गुणम् भक्ति न वाच्छिन्ना न निवर्तयति सायुज्य सेवा आरम्भवन् कल्कीरग्रिम आरम्भ इति शुद्धे हेतुः कश्यपदा पादित्वं जातो वामनरूपो ब्रह्मचारी पंचदश अवामनो अपि वामनकं रूपं कृत्वा बलेर्अद्यरागमादिति भक्तहितार्थं स्वस्य धर्मस्य च अन्यथा करणं पूर्वस्माद् विशेषः प्रत्यदानं दत्तस्य पूर्वकरणम् इह परः आयतनः पदत्रयं गमने कामित्वार्थ उत्तरार्धे निर्मित चरितं तु गमनमेव क्षत्रियां जातं परशुराम रूपं षोडशं सप्तदान्ये निर्बीजत्वं जातं पुनः ब्राह्मणाम् उत्पन्ना समृद्धा पुनः सप्तदा एवम् एकविंशतिदा निक्षत्रियावृत्तिं कृता पितृवधस्य निमित्तत्वेऽपि ब्रह्मरक्षे हेतुः यथा उपरिचरवर्षवमस्याद् गर्भात् जातायां दासकन्यायां तथा पराशरो जात वेदव्यास सप्तदश प्रकृति तृतीया वेदस्य तरुत्वं पूर्वनिर्मितम् अनन्तमूर्ति अग्नस्य ब्रह्मशिरस एका मूर्ति यावन्ता वेदभागेन प्रतिपाद्यते सा एका सागा एवम् अन्याञ्च यदपि ब्राह्मणनेव सर्ववेद पठनीयात् तथापि प्रमेयबलम् आश्रित्य एकेव मूर्ति सर्वान् मूर्तयः इति अल्पमेधसोऽपि पुरुषस्य वेदाध्ययनं भक्त्यार्थम् अपरस्य कालो यथा अवशिष्यते तदर्थं खण्डस्य कृत्वानिति अर्थः भिन्न प्रकमनार्थे रघुनाथादिरूपतयं वक्तुम् अतः परममिति उक्तम् क्षत्रिय भावोऽथ विवक्षितो यदपि सोम सूर्य भावेन द्विविधा तथापि सोमस्य वृद्धि क्षयरूपेण द्विरूपत्वात् त्रिधा निर्गुणम् नरदेवत्वं राजत्वं सुरकार्य रावणवध अवतार चरितं समुद्र निग्रह तथा मरुस्थलीकरणं परशुराम जयो बालीवध इत्यादि शब्दार्थ अतः परम अष्टादशे बलरामे आवेश कृष्णावतार 1920तमे अतः चकाराद्लोपछान्दस वस्तुतः सोमस्य एकदा श्लोके निर्गुणम् वर्ण एव इति वक्तव्ये ध्याद तद् राजा इति च तद् राजा संज्ञायां तद् राजस्य बहुषु इति प्रत्ययलोपे वृष्टि सुइति उक्तम् अतः हि चतुर्णाम् अवतारणं कृष्णरूपं स्थानं नारायणवंशस्य केशस्य सुत पावृष्टि च सनस्य भगवतस्य तत एकमेव रूपं बहुरूपत्वेन विवक्षितम् बलरामस्तु एकेव एवं पंच अवतारा जन्मदयं तदुक्तम् वृष्टि जन्मनि इति तथा लोके अपि नामदयं प्रसिद्धम् इत्यः रामकृष्णाविधि जन्म विशेष कार्यं तु भगवतेव कृतम् इत्यः भगवान् हरद्बलमिति भूपाहरणम् अवतार कार्यं सामान्यतो लोकप्रसिद्धम् भिन्न प्रकमार्थं कलो सम्यक् प्रवृत्ते तद्धर्म चत्वारे धर्म प्रचारे जाते सुरद्वेषां दैत्यराक्षसानां वैदिकेषु उत्पन्नानां वेदाध्ययनार्थं कीकटदेशेषु जीर्णस्य अजीर्णस्य वा सुतो मुद्दो जादित्यर्थम् अतिथि मान भिन्न प्रकम कुर्म आरम्भ बुद्ध्यान्तरं न पुरुषस्य अवताराः कल्केतु पुरुषस्य अवतारेभ्यः साविधि तथा कुर्मादि कुर्मस्य धन्वन्तरे विष्णुः नृसिंह कालस्य वामनो विष्णु वैश्वानर परशुरामः व्यासो विष्णुः ज्ञानस्य वसुदेवस्य राम शङ्करस्य बलराम चतुर्णां कृष्ण वसुदेवस्य बुद्धेति योगसन्ध्यायां जातायां समाप्तायां न सत्येव राजन भूरिश्च भूमि च शून्यप्रायम् तथापि विद्यमानमपि राजानो दस्यव प्रायग्रहणं विष्णुभक्ति प्रतिपादकत्वं ब्राह्मण संज्ञेन केषाञ्चित् तथात्वमिति अतः एवं विष्णु यशसा नाम संबल ग्रामे वैष्णव दशग्रहे पत्न्यां भविष्यति इत्यर्थ जगत्पति अवतार जगत क्षीणत्वाद उद्भव करते इत्यर्थः अवताराम एतावत्वं निवारयति अवतारा इति
सत्वनिधेरिति हेतुं पालनोद्भवन् एव अवश्य सत्वं निजायति च सम्मत्यार्थं संबोधनम् बहुकाल कर्षित्वान् अवतारणं स्वरूपमायता अविदासीनिति अविदासीन अक्षय जलस्य कुब्जा क्षुद्र प्रवाह दक्षिण देशे वसिता सर्वेषां सामान्यतः स्वरूपं प्रकृति परं च ऋषय इति द्वाभ्याम् ऋषय आर्यमादय मानवाम स्वयंभवादय देवावस्वादय मनुपुत्राप्यवृत्तादय महोजसा अन्ये चापि वीर्यवन्तः इति सर्वे सप्तमूर्तिर्भगवतो विष्णोरिरक्षयो कला धर्मवेशिन इत्यर्थः प्रजापतयो मरीचादय एवं कारेण अन्य संबंधं वारयति स्मृता इति प्रमाणम् पूर्वोक्ता कुमारादयस्तु केचन अंसा केचन कला ते च अवतार आवेशन वेदे निरूपिता चकारादनुक्तापि पुरुषो नारायणस्य ब्रह्मांड मूर्तिरंसा कला च काष्ठेऽपि तथा त्वं सामान्यतः प्राप्तं तु शब्देन व्यावर्तयति यस्य अंसा पुरुषादय स भगवान् कृष्ण इत्यर्थः सामान्यतः प्रयोजनमान्द्रेति इन्द्रादयो दैत्याः तैर्व्याकुलं जगतः मुण्डयन्ति सुखयन्ति पतियोगं च एते अवतारा पतिकल्पं च चतुर्दशमन्वन्तराणाम् असङ्ख्यातां च उक्त्वा यथा प्रयोजनं सर्वत्र अवतारिति बोधव्यम् कृष्णावतार प्रयोजनं न उक्तमिति त्वया च अज्ञानदोषं निवार्तयन् अवताराणां दुर्गुणयत्वम् गुह्यं जन्म गुह्यं भगवत इति भगवतः कृष्णस्य च जन्म गुह्यं गोप्यं च न प्रक्रिया च वक्तव्यमित्यर्थः तर्हि कथं निष्ठा इति आशंका या एतदवताररूपं सामान्यत्वास्पदोक्तं प्रयत्न सावधान शुचि शुद्ध स्वयं प्रातभक्त्या स्तोत्रपाठं कुर्वन्तः दुःखग्रामादं दुःखसमूहान् विशेषेण मुच्यन्ते जन्म रहस्य च ज्ञानाभावे अपि केवलं जन्म कीर्तनमात्रेणापि सर्वदुःखनिवृत्तिरर्थः श्रद्धया गुणं मुच्यते एवं पुरुषावतारां सहंसावतारै सपरिकरं निरूप्य तस्य विचारम् एतद्रूपम् इत्यादि पञ्चमे एतच्च ब्रह्माण्डात्मकं भगवतो रूपं पूर्वं ब्रह्मणमेव सत्त्वेनोपमानितरूपम् शरीरवेदेकेन आत्मनो अन्यत्र वृत्तिलाभाभावन् अरूपवदेव तत्प्रधानत्वायति न्यायेन ब्रह्मणे त्वतो रूपं नास्ति तदेतु चिदात्मन इति जडमेव रूपं भवति चैतन्यमात्रस्य मूर्तस्य रूपभावादिति शब्दात् तर्हि कथं ब्रह्माण्ड शरीरत्वमुक्तं मायागुणैर्विरचितमिति वैष्णवतन्त्रे आदिदैविकस्य च शक्तिर्माया तथा च तयोः गुणाः सत्त्वरजतमांसि तैरेव महदादयो जातः तैः स्वशरीर एव भगवत्शरीरं निष्पादितम् इदमिति स भगवत्शरीरम् अत्र भगवान् समाहितो भजनीयो भविष्यति तथा च महदादि कृपया भगवान् अत्र सन्निहित आविर्भूता तप्ता योगोलके बाह्ये अग्निरेव तिष्ठन्तीति बोधव्यम् ननु जड़रूपे कथम् अस्मिन् ब्रह्म प्रतीति तथा सति चैतन्यत्वं प्रति तथा च दृश्यत्वात् जडत्वात् च न भगवदावेशो अत्र अस्ति इति कथमिदं शरीरम् तथा यथा नभसीति अहं दृष्ट्वा देव दत्तवद् भगवान् सर्वं पश्यति तदपि शरीरादपि दृश्यं तथापि दृष्ट्वार्थमिति तद्व्यतिरेक्तस्यैव दृश्यत्वप्रतीति लोके तत्र ये महान्ता ते सर्वत्र ब्रह्माण्डे अयो गोलके भक्तिमेव भगवन्तं पश्यन्ति ये पुनः मूढाः ते तस्मिन् दृश्यत्वम् आरोपयन्ति ननु कथम् अन्यास्मिन् च अन्यधर्मारोप इति आशङ्का सदर्थान्मा यथा न वसीमे गोग इति वस्तुतस्तु आकाशो दृश्यः तथा च तदाधारात्वेन कथं मेघा दृश्यवयो येषामपि मते दृश्य तेषामपि मते न आकाशे मेघा किन्तु वायावेव तथा यथा अन्यत्र शीतानाम् अन्यत्र प्रतीति
अत विशिष्ट प्रतीतिरारोपितेन